अभिवादये अहमस्मि गवीशद्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। भुवनेश्वरे आरक्षिमहानिदेशकानां महानिरीक्षकाणां च सम्मेलने प्रधानमन्त्री मोदी नगरीयारक्षिव्यवस्था प्रकल्पान् प्रशस्तवान्। प्रत्येकं पदक्षेपः देशस्य शताधिकेषु नगरेषु प्रवर्तयितुमस्ति मोदिनः आह्वानम्। संसदः सदनयोः अद्य अनेकेषु प्रमुखविधेयकेषु भवेत् चर्चा। विदेशमन्त्री एस जयशंकरः भारत-चैना सम्बन्धेषु लोकसभायां समुत्तरेत्। महाराष्ट्रराज्ये प्रशासनसङ्घटनपराः सज्जताः तीव्रीभूताः। अद्य भवेत् भाजपा-विधायकदलीयम् उपवेशनम्। नूतनमुख्यमन्त्रिणः नाम अद्य भवेत् ज्ञातम्। एकनाथ शिंदे इत्यसौ सर्वथा समर्थनपरं वचनं ख्यापितवान्। बांग्लादेशे हिन्दुसमुदाये जायमानम् अत्याचारं विरुध्य देशे आक्रोशस्थितिः प्रवर्तमाना। विश्वहिन्दुपरिषद् अथ बजरङ्गदल इत्येताभ्याम् अद्य दिल्ल्यां क्रियेत विरोधप्रदर्शनम्। वीर सावरकरस्य अपमानप्रकरणे राहुल गान्धिः पुणे नगरस्य विशेषन्यायालये अद्य भवेत् उपस्थितः। तत्रैव दिल्ल्याः मुख्यमन्त्रिणम् आतिशी इत्येतां विरुध्य मानहानिप्रकरणे अपि राउज़ एवेन्यू न्यायालये भवेत् वादश्रवणम्। अथ वार्ताः विस्तरेण। ओडिशा राज्यस्य भुवनेश्वरे देशस्य आरक्षिमहानिदेशकानां महानिरीक्षकाणां च 49तमं सम्मेलनं सम्पन्नतां गतम्। प्रधानमन्त्री नरेन्द्र मोदी अपि एतस्मिन् त्रिदिवसीये सम्मेलने भागं गृहीतवान्। सम्मेलने स्वीये सम्बोधनक्रमे प्रधानमन्त्री कार्यप्रणाल्यां व्यापकतया परिष्कारार्थं कार्यक्षमतां च वर्धयितुं सहभागिभ्यः मन्त्रविशेषं प्रदत्तवान्। आङ्किकीयवञ्चनेन अन्तर्जालिकापराधेन कृत्रिमबुद्धिमत्ताकारणेन च उत्पद्यमानानां समाह्वानानां चर्चां कुर्वन् प्रधानमन्त्री भारतस्य कृत्रिमबुद्धिमत्तायाः शक्तिद्वयस्य अर्थात् कृत्रिमबुद्धिमत्ता आकाङ्क्षी भारतं च इत्येतयोः सदुपयोगार्थं सबलम् उक्तवान्। उपराष्ट्रपतिः जगदीप धनखडवर्यः रविवासरे कानपुरस्थितं भारतीय प्रौद्योगिकी संस्थानं गतवान्, यत्र उपराष्ट्रपतिः भारतस्य विकासे नवाचारस्य भूमिका इति विषये भारतीय प्रौद्योगिकी संस्थानस्य छात्रान् सम्बोधितवान्। सम्बोधनावधौ उपराष्ट्रपतिः उक्तवान् यत् इतिहासः अस्य तथ्यस्य साक्षी अस्ति यत् कस्यचिदपि देशस्य विकासः शिक्षां विना न अभवत्। कार्यक्रमे उपराष्ट्रपतिना जगदीप धनखडवर्येण सह उत्तरप्रदेशस्य राज्यपालपदासीना आनन्दीबेन पटेलः, विधानसभाध्यक्षः सतीश महानाः, संस्थाननिर्देशकः मानिन्दः अग्रवालः अपि उपस्थिताः आसन्। You are special to this country. You are very special to this country. You will have many options before you, but then you have to work very hard because you have to change. Historical evidence is before us that no nation has achieved greatness without leading technological revolutions. For Brexit to become a reality, India must similarly pioneer technological advancements. महाराष्ट्र राज्ये नूतन प्रशासनमालक्ष्य भाजपादलस्य विधायकदलीयोपवेशनम् अद्य भवेत्। भाजपादलस्य विधायकाः अद्य स्वीयं नेतारं चेष्यन्ति। भाजपादलस्य विधायकदलीयोपवेशने नेतृचयनं भवेत्, यो हि दलपक्षतः मुख्यमन्त्रिपदाय प्रत्याशी भवेत्। ह्यः निवर्तमानमुख्यमन्त्री एकनाथ शिंदेः उक्तवान् यत् सः नूतनमुख्यमन्त्रिचयने भाजपादलस्य निर्णयस्य समर्थनं करिष्यति। महाराष्ट्रनिर्वाचने महायुत्याः विजयानन्तरम् एकसप्ताहात् परं नूतनप्रशासनाय शपथग्रहणायोजनं साम्प्रतमपि न जातम्। एतस्मिन् विजये भाजपादलेन सर्वाधिकानि 32 आसनानि जितानि।
नूतनमहायुतिप्रशासनस्य शपथग्रहणसमारोहः डिसेम्बर् मासस्य 5 दिनाङ्के सायं दक्षिणमुम्बैनगरस्य आज़ाद मैदान प्राङ्गणे भविष्यति। एतस्मिन् समारोहे प्रधानमन्त्री नरेन्द्रमोदी अपि तत्र सम्मिलितः भविष्यति। राजस्थानस्य धर्मान्तरणविरोधपरं विधेयकं मन्त्रिमण्डलेन स्वीकृतं। केन्द्रीय संस्कृतिपर्यटनमन्त्री गजेन्द्रसिंह शेखावतः अस्य विधेयकस्य स्वागतं कृतवान्। केन्द्रीयमन्त्रिणा उक्तं यत् कस्यचिदपि बलात् धर्मान्तरणं न भवेत्। धर्मान्तरणं स्थगनाय निश्चितरूपेण एतादृशं विधेयकम् आनेतव्यमासीत् इति। जबरन कोई भी न हो, किसी का भी धर्मांतरण न हो, निश्चित रूप से होना ही चाहिए, आवश्यक भी है। और इस तरह का कानून राजस्थान में राजस्थान की सरकार लेकर के आ रही है, तो मैं उसका स्वागत करता हूं। उत्तर प्रदेश प्रशासनं प्रयागराजे महाकुम्भस्य आयोजनार्थं भव्यसज्जतां कुर्वदस्ति। एतस्मिन्नेव क्रमे योगी प्रशासनं महत्त्वपूर्णं निर्णयं स्वीकुर्वत् प्रयागराजस्थितं महाकुम्भक्षेत्रं नूतनजनपदत्वेन उदघोषयत्। नूतनः एषः जनपदः महाकुम्भमेला जनपद इति नाम्ना कथयिष्यते। कुम्भमेलके विशेषायोजनानि सुचारुतया सञ्चालनाय प्राशासनिककार्याणि च विना बाधाः सञ्चालनाय एतस्य विनूतनस्य जनपदस्य सङ्घटनं प्रशासनेन कृतम् इति। दिल्ल्याः मुख्यमन्त्रिणः आतिशी इत्येतस्याः एकं वक्तव्यमालक्ष्य अद्य राउज़ एवेन्यू न्यायालये तां विरुध्य मानहानिप्रकरणे वादश्रवणम् अद्य भवेत्। भाजपादलस्य प्रवक्ता प्रवीणशङ्करकपूरः आतिशी इत्येतस्याम् अथ अरविन्द केजरीवालस्य उपरि वर्तमानमुख्यमन्त्रिपदासीना आतिशी इत्येतस्याः वक्तव्यमाध्यमेन मानहानेः आरोपं कृतवान्। आतिशी इत्येतस्याः वक्तव्यमासीत् यत् भाजपादलेन केजरीवालस्य तत्कालिकप्रशासनम् अपाकरणाय आम आदमी पार्टी इति दलस्य विधायकैः सह सम्पर्कं कृत्वा धनस्वीकरणाय उक्तम् आसीत् इति। अपरत्र महाराष्ट्रराज्ये पुणे स्थिते एकस्मिन् न्यायालये काङ्ग्रेस्दलस्य नेता राहुलगान्धिः प्रस्तुतः भवेत्। हिन्दुत्वविचारकस्य वीरसावरकरस्य प्रपौत्रः सत्यकी सावरकरः राहुलगान्धी इत्येतं विरुध्य मानहानेः याचिकां प्रस्तुतवान् आसीत्। तेन राहुलगान्धिः आरोपितः यत् लण्डन्-नगरे मार्चमासे राहुलगान्धी इत्यनेन एकस्मिन् भाषणे वीरसावरकरस्य अपमाननं कृतमासीत्। पुडुचेरी अथ तमिलनाडु इत्येतयोः उत्तरतटवर्तिक्षेत्रेषु विनाशं कृत्वा फेन्जल् इत्याख्यः चक्रवाती-झञ्झावातः अधुना शिथिलः दृश्यमानः अस्ति। ऋतुविज्ञानविभागानुसारं फेन्जल् चक्रवातः विगतासु प्रायः 6 होरासु स्थिरः अस्ति, अथ क्षीणः जायमानः अस्ति। तत्रैव आगामिषु 12 होरासु चक्रवातः एषः अत्यल्पगत्या पश्चिमदिशि अग्रेसरः भवेत्, अथ तमिलनाडुराज्यस्य उत्तरवर्तिक्षेत्रं यावत् प्रभावं प्रदर्शयेत् इति सम्भावना अस्ति। संसदः शीतकालिकसत्रस्य अद्य द्वितीयसप्ताहः अस्ति। संसदः सदनयोः अद्य अनेकेषु प्रमुखविधेयकेषु चर्चा भवेत्। लोकसभायाम् अद्य पोतपरिवहनजलमार्गमन्त्री सर्बानन्द सोनोवालः, वित्तमन्त्रिपदासीना निर्मला सीतारामन् वर्या, रेलमन्त्री अश्विनी वैष्णवः महत्त्वपूर्णविधेयकानि प्रस्तोष्यन्ति। विदेशमन्त्री एस् जयशङ्करः भारत-चैना-सम्बन्धेषु लोकसभायां समुत्तरेत्। राज्यसभायां प्राकृतिकवातेन्धनमन्त्री हरदीपसिंहपुरी, नागरविमाननमन्त्री किञ्जरापु राममोहनः नायडुः महत्त्वपूर्णविधेयके प्रस्तोष्यतः। निखिले अपि देशे बाङ्ग्लादेशे अनारतं जायमानं हिन्दुसमुदायविरुद्धं हिंसादिकृत्यमालक्ष्य आक्रोशः प्रवर्धमानः अस्ति। विश्वहिन्दुपरिषद्, बजरङ्गदल इत्येताभ्यां सङ्घटनाभ्याम् अद्य राजधान्यां नवदिल्ल्यां तत्रत्यां हिन्दुसमुदायं विरुध्य जायमानहिंसादिकृत्यम् अवरोद्धुं प्रतिरोधप्रदर्शनं क्रियेत।
संयुक्तराज्यामेरिकादेशे नवनिर्वाचितेन राष्ट्रपतिना डोनाल्ड ट्रम्प इत्येतेन नियुक्तेभ्यः अनेकविभागानां प्रमुखेभ्यः मृत्युपराः तर्जनसन्देशाः प्रेष्यमाणाः इति संसूच्यते। संयुक्तराज्यामेरिकीयः साम्प्रतिकः राष्ट्रपतिः जो बाइडेन् इत्येतस्मिन् विषये उक्तवान् यत् तदीयं प्रशासनं FBI इत्येतेन अभिकरणेन सह यथापूर्वं संयुज्य कार्यं करोति। ट्रम्प इत्येतस्य प्रवक्त्री कैरोलिन लेविट इत्येतया उक्तं यत् गतदिनद्वयात् नूतनमन्त्रिमण्डले नामाङ्कितेभ्यः अथ तन्निकटवर्तिजनेभ्यः च मृत्युपरः तर्जनसन्देशः प्रेष्यमाणः अस्ति इति। एतेषु तर्जनसन्देशेषु मृत्युभयं प्रदर्श्य तद्रीतिविषये अपि उल्लिखितमस्ति। एतन्मध्ये संयुक्तराज्यामेरिकीयेन विशिष्टेन FBI इत्येतेन गुप्तचराभिकरणेन उद्घुष्टमस्ति यत् सर्वे अपि एते सम्भाव्याः मृत्युपराः तर्जनादेशाः गम्भीरतापूर्वकम् अस्माभिः स्वीक्रियमाणाः सन्ति इति। रोमानियादेशस्य उच्चतमन्यायालयेन राष्ट्रपतिनिर्वाचनविषये स्वीयनिर्णयः स्थगितः अस्ति। तत्रत्येन उच्चतमन्यायालयेन प्रथमचरणस्य निर्वाचनगतं मतदानं निरसनीयम् एतत्सम्बद्धः स्वकीयः विनिर्णयः डिसेम्बर् मासस्य 2 दिनाङ्कं नाम अद्य यावत् स्थगितः अस्ति। सिंगापुर देशे आयोज्यमानायाः विश्वशत्रुञ्जयप्रतियोगितायाः पञ्चमे क्रमे ह्यः भारतस्य डी गुकेशः अथ चीनदेशस्य डिङ् लिरेन् इत्यसौ च सम्मुखौ जातौ यत्र पुनरपि स्पर्धा समत्वे समाप्तिं गता। इतः प्राक् क्रीडितेषु 5 क्रमेषु क्रीडकद्वयमाध्यमेन रोचकस्पर्धाः सर्वैः दृष्टिं गताः। एवं 14क्रमसमन्वितायां विश्वशत्रुञ्जयप्रतियोगितायां 4 क्रमाः विना जयं पराजयं च सम्प्राप्ताः। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।